Don't forget to like, comment, share, and subscribe. Like this video to show your support. Leave a comment below. We'd love to hear your thoughts or questions. Share this video with friends who might enjoy it. And don't forget to subscribe and turn on notifications so you never miss an update. Your support means everything to us. Thank you. इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका वन्दना कश्यपः। आदौ मुख्यवार्ताः। राष्ट्रपति द्रौपदी मुर्मुः विकसित भारतस्य संकल्पं साकारयितुं समाजस्य प्रत्येकं वर्गस्य विशेषतः अत्यन्त निर्धन जनेभ्यः समानाधिकारस्य आवश्यकतायाः उपरि बलं प्रदत्तवती। प्रधानमन्त्री नरेन्द्र मोदी अद्य मेरा बूथ सबसे मजबूत इति कार्यक्रमस्य अन्तर्गतं भाजपा राष्ट्रिय जनतान्त्रिक संयुतेः कर्तृभिः सह अन्तर्जालीय पटल माध्यमेन संवादम् अकरोत्। बिहार राज्ये महासंयुत्या राष्ट्रिय जनता दलस्य नेता तेजस्वी प्रसाद यादवः विधानसभा निर्वाचनाय मुख्यमंत्री पदस्य प्रत्याशित्वेन उद्घोषितः। अन्ताराष्ट्रिय न्यायालयेन उक्तं यत् इस्राएल देशः फिलिस्तीन प्रदेशेषु अन्ताराष्ट्रिय मानव अधिकार नियमान् समर्थयितुं बाध्यः अस्ति। अपि च ऑस्ट्रेलिया देशे संजाते एकदिवसीय क्रिकेट क्रीडा स्पर्धायाम् ऑस्ट्रेलिया दलेन भारतदलं पराजितम्। वार्ताः विस्तरेण। राष्ट्रपतिः द्रौपदी मुर्मुः विकसित भारतस्य संकल्पं साकारयितुं समाजस्य प्रत्येकं वर्गस्य विशेषतः अत्यन्त निर्धन जनेभ्यः समानाधिकारस्य आवश्यकतायाः उपरि बलं प्रदत्तवती। पूर्व राष्ट्रपतेः के.आर. नारायणस्य योगदानं स्मरन्ती सा प्रोक्तवती यत् के.आर. नारायणन् स्वजीवनं राष्ट्रनिर्माणाय समर्पितवान्। के.आर. नारायणस्य व्यक्तम् आसीत् यत् शिक्षा सभ्यतायाः आधारः अस्ति तथा च कस्यापि समाजस्य विकासाय अत्यावश्यकी वर्तते। As our nation moved ahead to achieve the goal of Viksit Bharat, it is essential to ensure that all citizens, especially the weakest and most marginalized, get equal opportunities to realize their dreams. Sri K.R. Narayan has left behind a rich legacy of morality, integrity, compassion, and democratic spirit. As we remember him today, let us draw inspiration from his life, which was dedicated to nation building, to create a more inclusive, just, and compassionate India. अस्मिन् अवसरे राज्यपालः राजेन्द्रः विश्वनाथ आर्लेकर, पूर्व राष्ट्रपतिः रामनाथ कोविन्दः, बिहारस्य राज्यपालः आरिफ मोहम्मद खान च उपस्थिताः आसन्। स्वस्य सम्बोधने रामनाथ कोविन्दः अवदत् यत् केरलस्य लघुग्रामात् देशस्य सर्वोच्च पदं यावत् के.आर. नारायणस्य विलक्षण यात्रा देशं प्रति जनानां विश्वासं घोषयति। प्रधानमन्त्री नरेन्द्र मोदी अद्य मेरा बूथ सबसे मजबूत इति कार्यक्रमस्य अन्तर्गतं भाजपा राष्ट्रिय जनतान्त्रिक संयुतेः कर्तृभिः सह अन्तर्जालीय पटल माध्यमेन संवादम् अकरोत्। एकस्मिन् सामाजिक सन्देश माध्यमेन मोदी महोदयः प्रोक्तवान् यत् भाजपेति दलस्य कार्यकर्तारः अपूर्व ऊर्जा समर्पणं समेत्य कार्याणि कुर्वन्ति, येन बिहार सभा निर्वाचनेषु भाजपा दलस्य विजयं सुनिश्चितं वर्तते। सः अवदत् यत् संस्थायाः प्रत्येकस्मिन् स्तरे तेषां सहभागिता जनसम्पर्कात् संवादपर्यन्तं बृहत्तमं सामर्थ्यम् अस्ति। बिहार राज्ये महासंयुत्या राष्ट्रिय जनता दलस्य नेता तेजस्वी प्रसाद यादवः विधानसभा निर्वाचनाय मुख्यमंत्री पदस्य प्रत्याशित्वेन उद्घोषितः। कांग्रेस दलस्य निर्वाचन पर्यवेक्षक राजस्थानस्य पूर्व मुख्यमंत्री च अशोक गहलोतः पटनायाम् आयोजिते एकस्मिन् वार्ताहर सम्मेलने एनां घोषणां विहितवान्। अस्मिन् कार्यक्रमे महासंयुते दलानां वरिष्ठनेतारः उपस्थिता आसन्। श्री गेहलोतेन एतदपि घोषितं यत्
यदि महासंयुत्याः प्रशासनं रचयिष्यते तर्हि विकासशील इंसान दलस्य प्रमुख मुकेश साहनी उपमुख्यमन्त्री भविष्यति। सः अवदत् यत् भव्यसङ्घटनेन स्वस्य मुख्यमन्त्रिमुखं घोषितं, परम् एनडीए संयुतौ मुख्यमन्त्री मुखसम्बद्धाः स्थितिः अद्यापि स्पष्टा नास्ति। अस्मिन् अवसरे तेजस्वी प्रसाद यादवः महासंयुतैः कृतज्ञतां प्रकटितवान्। सहैव प्रोक्तवान् च यत् सः दलस्य अपेक्षां पूरयितुं प्रयतते। संस्कृतवार्तायां संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी भातृद्वितीया पर्वमालक्ष्य देशवासिभ्यः शुभकामना प्रदत्तवान्। सामाजिक सञ्चार माध्यमेन एकस्मिन् सन्देशे प्रधानमन्त्री प्रोक्तवान् यत् अयम् उत्सवः भातृभगिन्योः परस्परं प्रेम्णः विश्वासस्य च प्रतीको वर्तते। सर्वे जनाः स्वजीवने सुखं समृद्धिं सौभाग्यं च प्राप्नुयुः। श्रीमोदिना भातृभगिन्योः सम्बन्धम् अधिकं सुदृढीकर्तुं कामनामपि विहिता। प्रधानमन्त्री नरेन्द्र मोदी 22तमे आसियान शिखर सम्मेलने प्रातिभासिक माध्यमेन भागं ग्रहणं करिष्यति। एकस्मिन् सामाजिक सञ्चार माध्यमेन श्रीमोदी मलेशिया देशस्य प्रधानमन्त्रिणः अनवर इब्राहिम आसियान शिखर सम्मेलनस्य अध्यक्षतायै अभिनन्दितवान्। प्रधानमन्त्री आगामि शिखर सम्मेलनस्य सफलतायै स्वस्य शुभकामना प्रदत्तवान्। आसियान भारत व्यापक रणनीतिक सम्बन्धं सुदृढीं कर्तुं स्वस्य प्रतिबद्धतायाः पुनः पुष्टिम् अपि कृतवान्। श्रीमोदी विदेश मन्त्रालयेन एकस्मिन् वक्तव्ये उक्तं यत् प्रधानमन्त्री नरेन्द्र मोदी आसियान नेतारः च आसियान भारत सम्बन्धमाधृत्य संयुक्तरूपेण प्रगतेः समीक्षां करिष्यन्ति। भारतीय ऋतुविज्ञान विभागेन आन्ध्रप्रदेश कर्णाटक राज्ययोः प्रचण्डवृष्टेः सम्भावना प्रकटिता। अनेक विभागेन अंडमान निकोबार द्वीपसमूह, केरल माहे, कोंकण गोवा चेत्येतेषु राज्येषु अपि अतिवृष्टेः सम्भावना प्रतिपादिता। महाराष्ट्र, कर्णाटक, तमिलनाडु, पुदुचेरी, कराकल देशेषु अपि एतादृशी एव स्थितिं भवितुं शक्नोति। भारतीय ऋतुविज्ञान विभागेन लक्षद्वीप, मध्यप्रदेश, ओडिशा, तेलंगानां राज्येषु च मेघगर्जनं सम्भावना प्रकटिता। अन्ताराष्ट्रिय न्यायालयेन उक्तं यत् इस्राएल देशः फिलिस्तीन प्रदेशेषु अन्ताराष्ट्रिय मानव अधिकार नियमान् समर्थयितुं बाध्यः अस्ति। तथा च संयुक्त राष्ट्रसंघेन सह कार्यं कृत्वा गाजा प्रदेशस्य नागरिक जनान् उपशमनं प्रदातुं बाध्यः अस्ति। ऑस्ट्रेलिया देशे संजाते एकदिवसीय क्रिकेट क्रीडा स्पर्धायां ऑस्ट्रेलिया दलेन भारतदलं पराजितम्। आदौ मुख्यवार्ताः पुनरेकवारं। राष्ट्रपतिः द्रौपदी मुर्मू विकसित भारतस्य संकल्पं साकारयितुं समाजस्य प्रत्येकवर्गस्य विशेषतः अत्यन्त निर्धनजनेभ्यः समानाधिकारस्य आवश्यकतायाः उपरि बलं प्रदत्तवती। प्रधानमन्त्री नरेन्द्र मोदी अद्य मेरा बूथ सबसे मजबूत इति कार्यक्रमस्य अन्तर्गतं भाजपा राष्ट्रिय जनतान्त्रिक संयुते कर्तृभिः सह अन्तर्जालीयपटल माध्यमेन संवादम् अकरोत्। बिहारराज्ये महासंयुता राष्ट्रिय जनता दलस्य नेता तेजस्वी प्रसाद यादवः विधानसभा निर्वाचनाय स्वमुख्यमन्त्री पदस्य प्रत्याशित्वेन उद्घोषितः। अन्ताराष्ट्रिय न्यायालयेन उक्तं यत् इस्राएल देशः फिलिस्तीन प्रदेशेषु अन्ताराष्ट्रिय मानव अधिकार नियमान् समर्थयितुं बाध्यः अस्ति। अपि च ऑस्ट्रेलिया देशे संजाते एकदिवसीय
क्रिकेट क्रीडा स्पर्धायाम् ऑस्ट्रेलिया दलेन भारतं पराजितः। इति वार्ताः।